ष्णुर्वषट्कार भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च सर्वः शर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूशम्भुरादित्य पुष्कराक्षो महास्वरः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्पष्ट स्थविष्ठस्थविरोद्ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रितकुग्धाम पवित्रम् मङ्गलम् परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्दी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्श कृतज्ञकृतिरात्मवान् सुरेशः शरणम् शर्म विश्वरेता प्रजा भवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सिद्धः सिद्धिः सर्वादिरक्षितः कपिरमेयात्मा सर्वयोग विनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो वरारोहो महातपाः सर्वगः जनार्दनः वेद वेद विद्यंगो वेदांगो वेद विद्युराक्ष धर्माध्यक्षता चुरात्मा चतुर्व्यूहतुर्दश्र चतुर्भुज चतुर भ्राजिष्णुर्भोजन भोक्ता सहिष्णुर्जगदादिजह जेता विश्वयोने पुनर्वसु उपेन्द्रो वा ङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः योगी वीरः माधवो मधुः अतीन्द्रियो महावायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवपुश्रीमा न महा महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तु तपा पद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिष स्रग्विवाचत्पतिरुदारधीः अग्रणीर्ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अह संवर्तको वह्ने रनियो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणोन्नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थसिद्धसङ्कल्पः सिद्धितः सिद्धिसाधनः वृषा ही वृषभो विष्णुर्वृषपर्वा विषोदर वर्धनो वर्धमान विविक्त श्रुति सागर सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुहु नैक रूपो बृहद्रूप शिपिविष्ट प्रकाशन ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापन रुद्धस्पष्टाक्षरों मंत्रशंक्राम शरभास्कर अद्यतीं अमृताम शुद्धवोभानु शशबिंदु सूरेश्वरा हा आवश्यकं जगतसेतो सत्यर्हम्बा पराक्रमा हा भूता भव्यभवन्नाथा पवना पावनों नला हा कामहा कामकृत कांतक कामा कामा प्रदप्रभो नैकमायो महाशन अदृश्यो व्यक्तूप सहस्रजित जित इष्टो विशिष्ट शिष्टे शिखंडीरहुशोष क्रोधा क्रोध हृत्कर्ताबाधर अच्त प्रथित प्राण प्राणदो वासवाज अपामिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्द स्कन्दधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तार शूर शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मीपद्मनिभेक्षणः महर्धिरुद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलक्षर भो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देव श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदोद्ध्रुवः परधृक् परमस्पष्टस्तुष्टपुष्टशुभेक्षणः रामो विरामो विरतो मार्गो नेयोनयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुंठ पुष प्राण प्राणद प्रणव पृथु हिण्यगर्भ शत्रुघ्न व्याप्तो वायुरधोक्ष ऋतु सुदर्शन काल परी पिग्रह उग्र विश्रामो विश्व दक्षिण

वत्सरोवत्स लो वत्सी रत्नगर्भोधनेश्वरः धर्मगुग्धर्मद्धर्मी सदसत्क्षरमक्षरम् अविज्ञातात् सहस्रांशुर्विधाताभृतलक्षणः गभस्तिनेमिस्तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः पुरोगोपतिर्गोक्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजिपुरु सप्तमः विनयोजयः सत्यसन्धो दाशाहस्ताद्वताम् पतिः जीवो विनयिता साक्षी महोदधिशयोऽन्तकः अजो महाहस्वाभाव्यो जिता नत्र प्रमोदनः आनन्दोनन्दनो नन्दसक्य धर्मात्रिविक्रमः महश्री कपिल आचार्य कृतज्ञो मेतिनी पतिः त्रिपदस्त्रित महाशृंग कृतान्तकृत प्रिता, महावराहो गोविंद सुषेण कनकांगदी गुह्योगभीरो गहनो गुप्तश्च वेदास्वांगोजित कृष्ण धृढ संकर्षणोच्युत वरुणो वारुणो वृक्ष पुष्कर महामना महामनाः भगवान भगानंदी वनमाली हलायुध आदित्य ज्योतिरादित्य सहिष्णुर्गति स्नर्गति सत्तमः सुधन्वा खंड परशुधर मद्रविणप्रदः देवस्पृक्ष सर्वद्रव्यासो वाचस्पतिरयो निजः त्रिसामासामगर्ताम निर्वाणम्भिषक सन्न्यासकृच्छ मशन्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तितस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेम कृत् शिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमताम्बरः श्रीदश्रीश्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरश्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गश्शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतः स्थिरः भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम् नोमित विक्रमः कालनेमिनिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्देशव नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्मयज्वा महा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सद्भृतिस्सत्ता सद्भूतिस्सत्परायणः शूरसेनो येष्ठनः भूता वासो वासुदेव सर्वासु निलयो नलः दर्पहा दर्पदो दृप्तो पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् शतमूर्तिः शतानः शत्थ एको नैकः सवः किम् यत्तत्पदमनुत्तर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो व्राङ्गश्चन्दनाङ्गदीः पीरहाविषमशून्यो घृता क्षीरचलश्चलः अमानीमानतोमान्यो लोकस्वामी त्रिलोकधृत सुधा धरा सत्यधर तेजो वृषोद्युतिधर सर्वशस्त्रता प्रग्रहो निग्रहो व्यग्रो नईक श्रृंगो गदग्रज चुर्तिर्बाश्चतुहशति चुरात्मा चुर्भाद विवेक सवर्तो निवृत्तात्मा दुर्जयो दुरति दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गस्तु इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को सुवर्णबिन्दुरक्षोभ्यः सर्ववाकीश्वरेश्वरः महाहृदो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभ सुकृतः सिद्धशत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरुष्वर्थश्चाणोरन्ध्रनिषूदनः सहस्रार्चि सप्तैधा सप्तवाहनः अमूर्तिर नोचिन्त्यो भयकृद्भयनाशनः अनुर्गृहृशस्थूलो निर्गुणो महान् अधृतस्वधृतस्वस्य रागं शोभंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरोधनुर्वेदो दण्डो दमयितादमः अपराजित सर्वसहा नियन्ता नियमो यमः सत्ववान् सात्विकस्य सत्यधर्म परायणः अभिप्रायप्रियार्भोः प्रियकृतीतिवर्धनः विहाय सकतर्जोति सुरचित् होता भुगवे सूर्य सविता रविलोचनः अनन्तोहुत भुभोक्ता सुखदो नैकयोगजः अनिर्भिण्ण सदा मर्षी लोकाधिष्ठानमद्भुतः कृत्स्वस्ति स्वस्ति, स्वस्ति भोक्स्वस्ति दक्षिणः अरौद्रकुण्डलीचक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्बरीकरः अक्रूरपेशलो दक्षो दक्षिणः क्षमिणां नरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः रक्षणस्तन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रोगभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुविरोरुचिराङ्गदः

शंख द नन्द के चक्री शारंग धन्वा गदा धरह तथांग पाणि रक्षोभ्य सर्व प्रहरणा सर्व प्रहरणा ओम नमयते